अनं सहस्रपादाय चन्दनं आसनं ददामि, पादासनं ददामि, पद्यं ददामि, गन्धं ददामि, धूपादिपाठे दाहादि सर्वभूतानं सहस्रपादाय सहस्रपादाय सहस्रजिता एतान् निधाने यज्ञपवित्रं चन्दनं त्वा मण्डितं सहस्रपादाय गङ्गे च हजमुने च गोदावरी नर्मदे सिन्धु कावेरी शतकम्। ॐ गङ्गे च जमुने च गोदावरी वैष्णवे नमो विष्णु विष्णु हरिविष्णु शुक्लापरं च जीवनं चतुर्भुज वसनं ध्याति वज्रामि शरणगताः शङ्काः चक्रगदा पाणिग्रहक्रिया पुनरिकाख्यात्यं भद्रमास यदानि शुक्लपक्षादि द्वादशीतिथ्यादि सदा उत्तरभाद्रषडनक्षत्रादि सर्वोदयसहस्रनामधेयस्य गङ्गसहस्र सर्वाचत्रादि प्राणकुमार नामधेयस्य सत्य सत्यनारायण पूजा पंचदेवता पूजा होम कर्म संकल्प व्योत गंगे च जमुने च गोदावरी नर्मदे सिंधु कावेरी जल सिंधु शनि भवन्तु कुरुक्षेत्र गया गंगा धान प्रभाते विष्णुदेवाय विष्णु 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 ओम तो गंगा सविता गोदावरी नर्मदे सिंधु कावेरी जल सिंधु शनि भवन्तु कुरुक्षेत्र गया गंगा मासादि सर्वभूतान् यत्कुजा तन्मस्तु विष्णु विष्णु हरिविष्णु शुक्लावरं सजीवनं चतुर्भुज पसनं ददाति वज्रामि शरणगताः चनिकाः चक्राः गदापाणितविकर्या पुण्डरीकाख्य ॐ विष्णु विष्णु हरिविष्णु शुक्लावरं सजीवनं चतुर्भुज पसनं ददाति वज्रामि शरणगता ॐ नारायणाय नारायण खडवां स्थूलतनु गजवदनं भूरस्य भूमिरस्य दितिरस्य विश्वदाय दरित्रे पृथिवी द्रोहा पृथिवी माहि पृथिवी आदित्यादि नवग्रहदेवताभिगणा देवति नम विनायक लम्बोदर वक्रतुण्ड महाकायं सूर्य समप्रभा निमित कंड कंडाः पुरुष।